ଜୟ ଜଗନ୍ନାଥ। ଜଗଦମ୍ବା ପୂଜା ଅନୁଷ୍ଠାନର ଆଉ ଏକ ନୂଆ ଅଧ୍ୟାୟକୁ ଆପଣମାନଙ୍କୁ ପୁଣି ଥରେ ସ୍ୱାଗତ। ତ ଆଜିର ବିଷୟବସ୍ତୁ ହେଉଛି ବାସ୍ତୁ ପୂଜନ ବା ବ୍ରହ୍ମାଦି ଏକାଶିତ ବାସ୍ତୁ ପୂଜନ ପାଇଁ ଆମେ ପହଞ୍ଚିଥିଲୁ ଅଙ୍କରାନ୍ତିପୁରରେ, ଯେଉଁଠି ନବଗ୍ରହ, ବାସ୍ତୁ, ବର୍ଦ୍ଧନୀ ଏମିତି ବିଭିନ୍ନ ପ୍ରକାର ଦେବତାଙ୍କର ପୂଜା ଅର୍ଚ୍ଚନା ହୋଇଥିଲା। ତତ୍ସମେତ ହବନ ଆଦି କାର୍ଯ୍ୟ ହୋଇଥିଲା। ଆପଣ ତାକୁ ଦେଖନ୍ତୁ ଏବଂ ଅନୁଭବ କରନ୍ତୁ। ହସ୍ତେନ ରକ୍ତପୁଷ୍ପं ଗୃହୀତ୍वा ଶ୍ରୀ ଦୁର୍ଗାମାଧବं ଚିନ୍ତୟିତ୍वा ଶ୍ରୀ ଦୁର୍ଗାମାଧବौ ତौ ଭବଭବି କକରौ ପଦ୍ମପୌରାଣିକौ ତୁ ପାର୍ବତ୍ୟାः ସୌମ୍ୟରୂପं ସଗରସୁତତନୁ ବକ୍ଷସଂମୋହିତଶ୍ଚ ଗୌର୍ଯ୍ୟାः ସଞ୍ଚିନ୍ତନେନ ଖିଳପତିରହିତ ତସ୍ୟ ବଦ୍ध्वा ସତୀତ୍ୱं ତସ୍ମାଦାଦौ ସଦାର୍ଜୁ ସକଳ ଶୁଭ କରେ କର୍ମଣେ ବ୍ରହ୍ମଣେନ ଭୂର୍ଭୁବସ୍ୱଃ ଶ୍ରୀ ଦୁର୍ଗା ମାଧବାଭ୍ୟାଂ ନମଃ। ଶ୍ରୀ ଦୁର୍ଗା ମାଧବାଭ୍ୟାଂ ପାଦପଦ୍ମେ ସଚନ୍ଦନ ମନ୍ତ୍ରାକ୍ଷତ ପୁଷ୍ପାଣି ବହୁ ନମୋ ମାଧବାଭ୍ୟାଂ ନମଃ। ଶ୍ରୀ ଦୁର୍ଗା ମାଧବାଭ୍ୟାଂ ଆବାହୟାମି ଅତ୍ରାଗଚ୍ଛତ ଇହା ଗଚ୍ଛତ ଇହ ତିଷ୍ଠ ତତ୍ର ଧିଷ୍ଠାନ ପୂଜା ଗୃହ୍ୟ ଆବାହନ ସଂସ୍ଥାପନ ସନ୍ନିଧାନ ସନ୍ନିରୋଧନ ହୃଦୟ ନମ ଶ୍ରୀ ସ୍ୱାହା। ଶିଖାୟ ଭୂଷଣ କବଚା ନେତ୍ରାଭ୍ୟାଂ ଭୂଷଣ କବୃଷ୍ଟାସ୍ତ୍ରାୟ ଭଟ ଅପକୁଣ୍ଠନ ଧେନୁମୁଦ୍ରା ମୁଦ୍ଗଣ ମହାମୁଦ୍ରା ପରମିକଣା ନମୋ ନମଃ। ମନୋର୍ଜ୍ୟୋତି ଦୁଃଖତମାଜସ୍ୟ ବୃହସ୍ପତି ଯଜ୍ଞମಂ ଧନତରିଷ୍ଠ ଯଜ୍ଞ ସମಂ ଧାତୁ ବିଶ୍ୱଦେବାସଦେୟମାଦନ୍ତାମो ପ୍ରତିଷ୍ଠ ଅସି ପ୍ରାଣ ପ୍ରତିଷ୍ଠତୁ ଅସି ପ୍ରାଣ ଘ୍ରତୁ ଚ ଅସି ଦେବତ୍ୱମର୍ଚାୟ ମାମହତ୍ ଚକଚ୍ଛନି ଭୂର୍ଭୁବସ୍ୱଃ ଦୁର୍ଗା ମାଧବସ୍ୟ ପ୍ରାଣ ଇହ ପ୍ରାଣାः ପ୍ରାଣ ପ୍ରତିଷ୍ଠିତେ ବରଦୋ ଭବାः। ଦୁର୍ଗା ମାଧବାୟ ଆସनं ନମଃ। दुर्गमाधवाय पदासनं नमः। दुर्गमाधवाय पाद्यं नमः। दुर्गमाधवाय शिरासाज्ञं स्वाहा। अर्घ्यं देयात्मनियकं स्वराः। दुर्गमाधवाय पञ्चमकं स्नानं समर्पयामि। दुर्गमाधवाय पुरातस्नानं समर्पयामि। दुर्गमाधवाय हृदयं समर्पयामि। दुर्गमाधवाय नमस्ते। दुर्गमाधवाय स्वाहा। दुर्गमाधवाय स्वाहा। नारदं चापं धरं धनुमुद्रां मृदिगौर्ज महामुद्रा परमेणा नमः। ज्ञानाय नमः, धर्माय नमः, वैराग्याय नमः, ऐश्वर्याय नमः, ब्रह्मणे नमः, महालक्ष्मी नमः। भूर्भुवस्व ॐ श्री दुर्गामाधवाभ्यां नमः। अमृतो नैवेद्यकं स्वाहा। अमृतपुत्र नमसि स्वाहा। प्राणाय स्वाहा, पानाय स्वामिना उदनाय समानाय स्वाहा। अमृतविधानमसि स्वाहा। क्रमकं नमः। प्रमुखं ते आचमनकं सदा हस्ते पुनः पुष्प गृहीत्वा दुर्गामाधव प्रीतये ध्यानो त्रैलोक्यं धारचक्रे तदुपरिगमढं तत्र यानन्तमूर्ति तस्मात् विकसितकृतशेखरतनु कृत्तिका सूतमेरु तत्र त्वं सन्तमूर्ति मणिमयमुकुटं भूषितं कुण्डलाढ्या श्रीदुर्गामाधवाभ्यां सरसिजनिलयां सन्ततं चिन्तयामि। श्रीदुर्गामाधवाभ्यां सरसिजनिलया सन्ततं चिन्तयामि। भूर्भुवस्व दुर्गामाधवाभ्यां नमः। पादपद्मे सचन्दनमन्त्राखितपुष्पाणि बहुषठ नमो नमः। पतये नमः। ॐ घोरसीति मन्त्रस्य प्रजापतिऋषिः प्रस्तरपङ्क्ति छन्दः पृथिवीदेवता भूमिस्पर्शनेमि नियोगः भूरसि भूमिरस्य दितिरसि विश्वधाया विश्वस्य भुवनस्य धर्ति पृथिवीं दक्ष पृथिवीद्रुह्यं पृथिवीमाहिंसे। ॐ मानस्तोकिति मन्त्रस्य कुरुकुच्छऋषिः अधिजगति छन्दः एकरुद्रदेवता गोमयो सेचने विनियोगः। ॐ मानस्तोकीतनयमान आयुषिमान गोषुमान अश्वेश्वरिसह मान विरान रुद्राभिवान सदमित्रस्य प्रजापतिऋषिः जदुः छन्दः धन्यदेवता धन्यस्थापन विनियोगः। ॐ धन्यमसि धनुहि देवान् धनुहि यज्ञं धनुहि यज्ञपते धनुहि मां यज्ञन्यम्। ॐ चित्रं चित्रं देवानाम् इति मन्त्रस्य कौश्च ऋषिः भूरि गार्गिदृष्टिछन्दः सूर्यदेवता रजोन्यासे विनियोगः। ॐ चित्रं देवा मुदगा। ॐ आजिघ्रकलश इति मन्त्रस्य कुरुविन्द ऋषिः महापङ्क्तिछन्दः रोहिणी गौ देवता कलशस्थापने विनियोगः इति मन्त्रस्य सुनहस्य परुषिः तिष्ठुपछन्दः वरुणदेवता घटे जलपूरणे विनियोगः। वरुणस्य वरुणस्य संवत्सजनिस्तु वरुणस्य ऋतधन्यसि वरुणस्य वरुणस्य मसि वरुणस्य ऋतनमासिदः। त्वं भुर्वस्वः पुनश्च गङ्गाद्या सहिता इति मन्त्रस्य सिन्धुः परुषिः गायत्रछन्दः वरुणदेवता तीर्थावाहने विनियोगः। ॐ गङ्गाद्या सहितः सर्वा समुद्रां संसरासितायन्तु यजमानस्य दुरितक्षयोगार्व गङ्गे च जमुनेश्चैव गोदावरी सरस्वती। नर्मदे सिंधु कावेरी जलेस्मिन् सन्निधि कुरुः तदाहरम पर्णायोति मन्त्रस्य भार्गव ऋषिः गायत्री छन्दः श्री हरिदेवता वट्याम्रपत्र दाने विनियोगानम पर्णाय इति मन्त्रस्य प्रजापति ऋषिः साध्ववान् प्रजापति साध्ववान् ऋषिः अनुष्टुप् छन्दः विष्णुर्देवता औषधि प्रक्षेपणे विनियोगहं जा औषधि पूर्वाजात देवाभ्यस्त्रीजुगपुरामुरन्नु शतधामानि सप्त च ओम हिरण्यगर्भ इति मन्त्रस्य हिरण्यगर्भ ऋषिः तिष्ठुप् छन्द प्रजापति देवता कलशे रत्न प्रक्षेपणे विनियोगः हिरण्यगर्भः समवर्तताग्रे भूतस्य जातः पतिरेको आसीत् सदाधार पृथिवीं द्विमता मां कस्मै देवा हविषा विधेम पूर्णादविति मन्त्रस्य प्रजापति ऋषिः अनुष्टुप् छन्दः इन्द्रो देवता पूर्णसरावदाने विनियोगः पूर्णादवि परापत सुपर्णा पुनरापत वस्नेव विक्रणावः ईशमूजं सदप्रतः जाः फला इति मन्त्रस्य परमेष्टि ऋषिः त्रिष्टुप् छन्द वनस्पति देवता वटे श्रीफलदाने विनियोगः जाः फलानि जतस्वया इति मन्त्रस्य प्रजापति ऋषिः विराट पङ्क्ति छन्दः स्वदेवता वस्त्रदाने विनियोगः जतस्वया वास ॐ श्रीयाश्रित इति मन्त्रस्य उत्तरनारायण ऋषिः त्रिष्टुप् छन्दः लक्ष्मी देवता घटे पुष्पदाने विनियोगः हं श्री लक्ष्मी च पतिया वहोरात्रि नक्षत्राणि रूपमयि शून्य व्यापन्न इस्मैशान मुम्मैशान सर्वलोको मयि शानः पुं कण्डकण्डक इति मन्त्रस्य अग्निऋषिः अनुष्टुप् छन्दः श्रीदेवता घटदीपपत्रदाने विनियोगः कण्डकण्डक पौरहन्ति पुरुषः पुरुषस्वयेवेन दुर्वे प्रतन्तु सहस्रेण शतेन च वतरिति मन्त्रस्य प्रजापतिऋषिः त्रिष्टुप् छन्दः श्रीदेवता घटे वतरिपत्रदाने विनियोगः त्वं वदरि कण्टक भूरि शत्रुवंश क्षयङ्करि वदर्ज्या वर्धते नित्यमायु प्रख्यानसो बलम्मा ओं अलङ्करणमसि इति मन्त्रस्य प्रजापतिऋषिः अलङ्करण देवता घटे अलङ्करणे विनियोगः ओं अलङ्करणमसि भूयो अलङ्करणमे भूयात् कलशस्य मुखे रुद्रा कण्ठे विष्णु प्रकीर्तित अधश्चैव स्थितो ब्रह्मा मध्यमात्रो गणाश्रुता कुख्यौ च सागर सप्त सप्ताधिपाश्च मेदिनी उदरे सर्वतीर्थानि चिन्तयित्वा प्रभुजयेत् पूर्वस्वः गणानत्वा गणपति गुं हवामहे। श्रीमान् श्री महागणपते नमः। गणपतये कुम्भस्य दक्षिणपार्श्वे गणपते मा बाह्यामत्रागच्छत। ॐ वरुणस्य मनमसि संवसजनिता वरुणस्य ऋतुधन्यसि वरुणस्य ऋतुधनमसि वरुणस्य ऋतुधनमासित वरुणस्य ऋतुसदनमासितः कुम्भस्य उत्तरभागे वरुणाय नमः। वर्तमानो निवेशनमुदं च हिरण्येन सवितार्थेन देवयाति भुवनानि पश्यन् कुम्भस्य पश्चिमभागे उमादित्यादि नवग्रहाय नमः। मावाह्यामि अत्रागच्छत। ॐ भ्रातारमिन्द्रमपितारमिन्द्रं हवे हवे स्ववसुरमिन्द्रं ह्यामि चक्रपुरोहितमिन्द्रं गो स्वस्ति नमघवा ध्वातीन्द्रः कुम्भस्य पूर्वभागे इन्द्रादि दशदिगपालेभ्यो नमः। ॐ शतग्रामे चतुरण्यजस्य भायन्तीन्द्रियजैनश्चक्राः मावयामिदं कृतवजामहे भूर्भुवस्व कुम्भस्य मध्यमभागे श्रीमान् श्रीगणपतः ग्राम्यदेवतायै नमः। ग्राम्यदेवताय मावाह्यामत्रागच्छति ह्यागच्छति यतिष्ठत पत्राधिष्ठानकृतपूजाकृण्यावाहनसमुद्रां प्रदर्श्यत। मनो ज्योतिषमाजस्य बृहस्पतिकं तं तुष्टयज्ञसंयं धातु विश्वदेवा सदैहमादन्तामो प्रतिष्ठस्य प्राण प्रतिष्ठतु अस्य प्राणग्रहस्य चकस्य भूर्भुवस्व घटाचित गणपत्यादि द्वाविंशदेवता अत्र घटे प्राण प्रतिष्ठिते वरद भव भूर्भुवस्व गणपत्यादि घटाचित द्वाविंशदेवता तथा विभागम्। ध्याये सिंहगतं विनायकमुमुः दिग्बाहो माध्ये जुगे त्रेतायां तु मयूरवाहनमुमु षड्बाहुकं सिद्धिदं द्वापरे तु गजाननं जुगभुजं रक्ताङ्गरागं विभुं तुर्ये तु द्विभुजं सिताङ्गरुचिरं सर्वार्थदसिद्धिदम्। आयुर्देहि यशो देहि श्रियं देहि त्वमेव च पुत्र पौत्रं च देहि मे गणनायक। सूर्य समाघरज्ञ दिवा शुक्र किराहवः केतुरेते प्रयच्छन्तु ममायो बलमूर्तमम्। सौवर्णाम्बुजमध्यगात्रनयना सौदामिनी सन्निभां शङ्खं चक्रं वराभयनिधि चन्द्रकला बिभ्रतिं राज्ञेया गदारकुण्डलधरा मा कण्डलाजौ स्थिता ध्याये विन्ध्यनिवासिनीं शशिमुखी पार्श्वस्थ पञ्चाननं। स्थानेश्वरि नमस्तुभ्यं रूपसख्य प्रदायिने स्थानकामप्रदे देवी सदा मङ्गलकारिणे पूर्णसा पूर्णसङ्कासा पूर्णश्चैव मनोरथा पूर्णकुम्भप्रसादेन यज्ञं मे पूर्णतां व्रजे। पूर्वस्व पूर्णकुम्भाय नमः। गणपति आवाहित साङ्गपाङ्ग सपरिवाराय घटार्जित द्वाविंशतिपदाभ्यपातपतमे सचन्दन मन्त्रपुष्पाञ्जलि बहु षट् समर्पयामि। नमो नमः। नमस्करोमि। महामुद्राणि वेदयामि। धर्माय नमः, ज्ञानाय नमः, वैराग्य नमः, शुद्ध्याय नमः, ब्रह्मणे नमः, महालक्ष्मे नमः। ॐ उग्रते नमः। समर्पयामि, निवेदयामि। ॐ प्राणाय स्वं गैरा स्वं अपरा स्वं उदरा स्वं समराय स्वाहा। नैवेद्यार्थे सदा हस्ते पुष्पाणि गृहीत्वा श्रीमत्पयोनिधे निकेतन चक्रपाणे भोगेन्द्र भोगमणिरञ्जित पुण्यमूर्ते जोगीश शाश्वत शरण्य भवाब्धिपूत लक्ष्मी नृसिंह मम देहि करावलम्ब। ब्रह्मेन्दु रुद्रमरुद किरीटकोटि संग्रटिताङ्घ्रिकमला मलकान्तिकान्त लक्ष्मी लसत्कुचसर रुहराजहंस्य लक्ष्मी नृसिंह मम देहि करावलम्बं लक्ष्मी नृसिंह मम देहि करावलम्ब लक्ष्मी नृसिंह मम देहि करावलम्ब। भूर्भुवस्वः लक्ष्मी नृसिंहाभ्यां नमः। पादपद्मे सचन्दन मन्त्राकृतपुष्पाणि बहु षट नमो नमः। लक्ष्मी नृसिंह पूजा परि बद्धनिकट पूजा परि सन्तुष्टो वरदा भवतु। आवाहनार्थे ध्यानपुष्पं समर्पयामि। ॐ सौं शिखिन्ये नमः। ॐ पर्जन्याय नमः। ॐ जयन्ताय नमः। ॐ कुलिशायुधाय नमः। ॐ सूर्याय नमः। ॐ सत्याय नमः। ॐ घोषाय नमः। ॐ आकाशाय नमः। ॐ वायव्ये नमः। ॐ पुष्पाय नमः। ॐ विदत्थाय नमः। ॐ बृहत्सदाय नमः। ॐ गन्धर्वाय नमः। ॐ जमः नमः। ॐ भृङ्गराजाय नमः। ॐ मृगाय नमः। ॐ पीतरः नमः। ॐ दैवानिकाय नमः। ॐ सुग्रीवाय नमः। ॐ पुष्पदन्ताय नमः। ॐ वरुणाय नमः। ॐ असुराय नमः। ॐ शोषाय नमः। ॐ बाबाय नमः। ॐ रोगाय नमः। ॐ अहिर्बुध्ने नमः। ॐ मुख्याय नमः। ॐ भल्लट्टाय नमः। ॐ सोमाय नमः। ॐ सर्पाय नमः। ॐ अदितये नमः। ॐ दीतये नमः। ॐ आपहं नमः। ॐ सवित्रे नमः। ॐ जयाय नमः। ॐ रुद्राय नमः। ॐ अर्जम्माय नमः। ॐ सविताय नमः। ॐ विभुस्वदे नमः। ॐ विबुद्धाधिपाय नमः। ॐ मित्राय नमः। ॐ राजक्ष्मणाय नमः। ॐ पृथिध्वराय नमः। ॐ आपवस्नाय नमः। ॐ ब्रह्मणे नमः। ॐ चरक्यै नमः। ॐ विदर्ज्यै नमः। ॐ पुतनायै नमः। ॐ पापराक्षस्यै नमः। ॐ स्कन्धाय नमः। ॐ अर्जम्माय नमः। ॐ कुम्भुकाय नमः। ॐ पिळपिच्छाय नमः। ॐ इन्द्राय नमः। ॐ अग्नये नमः। ॐ जमाय नमः। ओं नैऋताय नमः। ओं वरुणाय नमः। ओं वायव्ये नमः। ओं कुबेराय नमः। ओं ईशानाय नमः। ओं ब्रह्मणे नमः। ओं अनंताय नमः। ओं वज्राय नमः। ओं शक्तये नमः। ओं दंडाय नमः। ओं खड्गाय नमः। ओं पाशाय नमः। ओं अंकुशाय नमः। ओं गदाय नमः। ओं त्रिशूलाय नमः। ओं पद्माय नमः। ओं चक्राय नमः। ओं तथैव दिक्पालानां वामे ओं मातंगाय नमः। ओं मेषाय नमः। ओं महिषाय नमः। ओं प्रेताय नमः। ओं मकराय नमः। ओं हिरणाय नमः। ओं नराय नमः। ओं हंसाय नमः। ओं कूर्माय नमः। ओं तत्रैव रक्तपरिधौ अष्टदिक्षु पूर्वादिक्रमेण ओं अनन्तनागाय नमः। ओं वासुकिनागाय नमः। ओं तक्षकनागाय नमः। ओं कर्कोटकनागाय नमः। ओं शंखनागाय नमः। ओं कुलिकनागाय नमः। ओं पद्मनागाय नमः। ओं महापद्मनागाय नमः। ओं भूर्भुवः स्वः दुर्जयायै नमः। ओं विकटायै नमः। ओं घोरायै नमः। ओं भीषणायै नमः। ओं भयानकी नमः। ओं जमदष्ट्राय नमः। ओं कालजिह्वाय नमः। ओं क्रोशिन्ये नमः। ओं ताडिन्ये नमः। ओं हैतुकाय नमः। ओं त्रिपुरांघ्रे नमः। ओं अग्निवेतालाय नमः। ओं अग्निजिह्वाय नमः। ओं कालाय नमः। ओं करालाय नमः। ओं एकपादाय नमः। ओं भीमाय नमः। ओं गंधमाल्याय नमः। ओं ज्वालासाय नमः। तत्रैव पूर्वादिक्रमेण ओं इंद्राण्यै नमः। ओं कौमार्यै नमः। ओं ब्राह्मण्यै नमः। ओं वाराह्यै नमः। ओं चामुण्डायै नमः। ओं वैष्णव्यै नमः। ओं माहेश्वर्यै नमः। ओं महालक्ष्म्यै नमः। ओं वास्तुस्पते मन्त्रस्य वसिष्ठ ऋषिः त्रिष्टुप्छन्दः वास्तुस्पतिर्देवता वास्तुपुरुषमावाहने विनियोगः ततः मुद्रादर्शनं हलं पाशं शङ्कुशं च अभयं वरधेनुकं योनि चैव महायाने दर्शयेत् पाशिपूजने। अष्टमुद्राः श्रीवास्तुपुरुषम् अर्चयेत्। हस्ते पुष्प गृहीत्वा वास्तुप्रीतये ध्यानः। शुभ्राङ्गः नक्रः पाशिवरुणो जादसां पीतः यावत्पूजावसानं च तवत्त्वां सन्निधे कुरु। शुद्धास्फटिकवर्णाभ श्वेतहाराम्बरावृत पाशहस्त महाबाहो दयां कुरु दयानिधे। भूर्भुवस्व वास्तुपुरुषाय नमः। मंत्रपादपद्मे ध्यानपुष्पाञ्जलि बहुशत नमो नमः। ततः ओं वास्तुस्पदे प्रतियानि ह्रस्वान् अंगुष्ठाभ्यां नमः। ओं शवसो अनमी वा भवानः तर्जनीभ्यां स्वाहा। जत्वे महे प्रतिसन्नो जुषस्व मध्यमाभ्यां बहुशठ सन्नो भव अनामिकाभ्यां हों द्विपदे कनिष्ठाभ्यां बहुशठ संपदे संचतुष्पदे करतलकरपृष्ठाभ्यां अस्त्राय फटाः। ओं वास्तुस्पदे प्रतिजानि भस्मान् स्वावसो अनमीव भवानः जत्वे महे प्रतिचन्नो जुषस्व सन्नो भव द्विपदे संचतुष्पदे भूर्भुवस्वः वास्तुपुरुषाय नमः। ब्रह्मादि एकाशित वास्तुपुरुषेभ्य इह वास्तुमण्डलोपरि मा बाह्यामि। अत्रागच्छता ह्यागच्छता यतिष्ठत अत्राधिष्ठान कुरुत पूजा गृह्ण्या आवाहना संस्थापना सन्निधान सन्निरोधना सकलीकरण हृदयाय नमशेषे स्वाहा शिखाय बहुषटकवचाय हौं नेत्राभ्यां बहुषटकरतलकपृष्ठाभ्यां अस्त्राय पटा अवगुण्ठना ध्येयमुद्रा अमृतिकरण महामुद्रा परमीकरणानि नमः। ततः प्राणप्रतिष्ठा कुर्यात्। ॐ मनोर्ज्योतिषुखतमाजस्य बृहस्पति जज्ञामिमं तनतो अरिष्टजज्ञसमिमं दधातु विश्वदेवा सदह्यमादयन्तामो प्रतिष्ठा अस्य प्राणप्रतिशतु अस्य प्राणखिरतु च अस्य देवत्वमरचाय मामहदिकश्चने। ॐ वास्तुपुरुषाय विद्महे देवाधिष्ठानाय धीमहि तन्नो वास्तुः प्रचोदयात्। ॐ वास्तुसाय विद्महे देवाधिष्ठानाय धीमहि तन्नो वास्तु प्रचोदयात्। ॐ वास्तुसाय विद्महे देवाधिष्ठानाय धीमहि तन्नो वास्तु प्रचोदयात्। ॐ चतुर्मुखाय विद्महे वेदगर्भाय धीमहि तन्नो ब्रह्मा प्रचोदयात्। ॐ चतुर्मुखाय विद्महे वेदगर्भाय धीमहि तन्नो ब्रह्मा प्रचोदयात्। ॐ चतुर्मुखाय विद्महे वेदगर्भाय धीमहि तन्नो ब्रह्मा प्रचोदयात्। भूर्भुवस्वः एकाशित वास्तु समेत ब्रह्मादि सर्वदेव देवता इह वास्तु मण्डलपरे प्राण प्रतिष्ठिते वरदो भव। ततः उपचार पूजां कुर्यात्। भूर्भुवस्व वास्तु पुरुषाय नमः। तथा विभागम् आसनं नमः। वास्तुपुरुषाय तथा विभागं पदासनं नमः। वास्तुपुरुषाय तथा विभागं पाद्यं नमः। शिरसे अर्घ्यं स्वाहा पञ्चमृतार्घ्येण स्नानं मुद्रा सुधाकरण स्नानं मुद्रा हृदयं नमः। सिन्दूरं समर्पयामि। नासाग्रधूपः स्वाहा चक्षुषदीपः स्वाहा धूपदीपार्थं आचमनेकं सदा नैवेद्यं वृक्षणं वृक्षणं देव जागरणं दामुण्डनं देव मुद्रामृतिकृत्य महामुद्रा निवेदयामि। ज्ञानाय नमः, धर्माय नमः, वैराग्याय नमः, ऐश्वर्याय नमः, ब्रह्मणे नमः, महालक्ष्मी प्रणवेन शोधयितान् ॐ वास्तुस्पते प्रतिजानि भस्वन् सवसो अनमेव भवानः यस्ते महे प्रतिसन्नो युषस्व सन्नो भवतु पते सम्प्रतिष्ठते वेदगर्भाय विद्महे चतुर्मुखाय धीमहि तन्नो ब्रह्मा प्रचोदयात्। भूर्भुवस्वः ब्रह्मादिकाचितवास्तुपुरुषद्योधाव्यागम अमृतो नैवेद्यकमस्वधामृतपुस्त्रणमसि स्वाहा। ॐ प्राणाय स्वाहा, अपानाय स्वाहा, व्यानाय स्वाहा, उदानाय स्वाहा, समानाय स्वाहा, अमृतविधानमसि स्वाहा। प्रमुखं नमः। आचमनकं स्वधा हस्ते पुष्प गृहीत्वा वास्तुप्रीतये ध्यानं शशधर समवर्ण रत्नहार ज्वलाङ्ग कनकमुकुटचूडा सर्पजज्ञापवीतम् अभयवरदहस्तं सर्वलोकैकनाथ त्वमेह भुवनरूपा वास्तुराजं नमामि। अरुणिता मणिवर्ण कुण्डलालोलकर्णां सुजीता सुभग सौम्यं दण्डपाणि सुरेश्वरं निखिल जननिवासं विश्वबीजस्वरूपं नत जन भयान भयनाग वासुदेवं भजामि। चतुर्भुजं महाकायं जटामण्डल मस्तकं त्रिलोचनं करालास्यं हारकुण्डल सुशोभितं लम्बोदरं दीर्घकर्ण लोमश पीतवाससं गदा त्रिशूल परशु खट्वाङ्ग ध्वजं करे असि चर्म धरोर्वीर्यैः कपिला सदिविभ्रूतं शत्रूणामन्तकं। ॐ मकराय, ॐ हिरणाय, ॐ नाराय, ॐ हंसाय, ॐ कूर्माय, ॐ भूर्भुवस्व अनन्तनागाय, ॐ वासुकीनागाय, ॐ तक्षकः नागाय, ॐ कर्कोटकः नागाय, ॐ शङ्खः नागाय, ॐ कुलिकनागाय, ॐ पद्मः नागाय, ॐ महापद्मः नागाय, ॐ दुर्जयाय, ॐ विकटाय, ॐ घोराय, ॐ। भीषणायै स्वाहा च विषणायै ओम भयानक्यै स्वाहा च भयानक्यै ओम समदंष्ट्रायै स्वाहा च समदष्टायै ओम कालजिह्वायै स्वाहा च कालजिह्वायै ओम क्रोशिन्यै स्वाहा च उत्पवसिन्ये ओम तारिण्यै स्वाहा च तारिण्ये ओम हैतुकाय स्वाहा च हैतुकाय ओम त्रिपुरांध्राय स्वाहा च त्रिपुरान्ध्राय ओम अग्निवेताळाय स्वाहा च अग्निदाराय ओम अग्निजिह्वाय स्वाहा च जिह्वाय ओम काळाय स्वाहा च काळाय ओम कराळाय स्वाहा च कराळाय ओम एकपादाय स्वाहा च एकपादाय ओम भीमरूपाय स्वाहा च भीमरूपाय ओम गंधमाल्याय स्वाहा च गन्धमाल्याय ओम ज्वालासाय स्वाहा च जलासाय ओम इंद्राण्ये स्वाहा च इन्द्राण्ये ओम कौमार्ये स्वाहा च कौमार्ये ओम वा ब्राह्मण्ये स्वाहा च ब्रह्मण्ये ओम वाराहे स्वाहा च माराये ओम चामुण्डाये स्वाहा च चामुण्डाये ओम वैष्णव्ये स्वाहा च वैष्णव्ये ओम माहेश्वर्ये स्वाहा च माहेश्वर्ये ओम महालक्ष्मी स्वाहा च महालक्ष्मी ओम वास्तुस्पते प्रतिजानि हस्वां शवसो अनमीव भवानः जत्ते महे प्रतिजन्नो जुस्वस्व सन्नो भवद्वीपदेशं चतुष्पदे स्वाहा। इदं वास्तुपुरुष पुरुषाय ओं वास्तुस्पते प्रतिजानि हस्वान् शवसो अनमीव भवानः जत्ते महे प्रतिजन्नो जुस्वस्व सन्नो भवद्वीपदेशं चतुष्पदे स्वाहा इदं वास्तुपुरुषाय ओं वास्तुस्पदे प्रतिजानि हस्वान् शवसो अनमीव भवानः जत्ते महे प्रतिजन्नो जुषस्व सन्नो भव द्विपदेशं चतुष्पदे स्वाहा इदं वास्तुपुरुषाय ओं वेदगर्भाय विद्महे चतुर्मुखाय धीमहि तन्नो ब्रह्मा प्रचोदयात्। स्वाहा इदं ब्रह्मणे ओं वेदगर्भाय विद्महे चतुर्मुखाय धीमहि तन्नो ब्रह्मा प्रचोदयात्। स्वाहा इदं ब्रह्मणे ओं इदं गाय ओं भूः वं वहं स्वाहं जनहं तपहं सत्यं तस्य भीतुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। आपोर्जते संवृता ब्रह्मा भूर्भुवस्वरो। स्वाहा इदं सावित्रिदेव्यै ओं पापगानाः सरस्वती वाजेभिर्वाजनिपति यज्ञावष्टो धियावसो। स्वाहा इदं सरस्वती देव्यै ओं गणपति गौरी पद्मासति मेधा सावित्री विजया जया देवसेना स्वाहा श्रद्धा मात्र लोकमात्र साधुते पृष्ठे क्षमा तुष्टि आत्मनो कुलदेवता। स्वाहा इदं गुर्जादशास्वत्रणेभ्यः ओं श्रीं दुर्गा माधवाभ्याम स्वाहा इदं दुर्गमाधवाभ्यां ओं श्री दुर्गा माधवाभ्याम स्वाहा इदं दुर्गमाधवाभ्यां ओं श्री दुर्गा माधवाभ्याम स्वाहा इदं ओं दुर्गमाधवाभ्यां नमो भगवते वासुदेवाय स्वाहा इदं नारायणाय ओं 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 नमो भगवते वासुदेवाय स्वाहा इदं बलभद्राय ओं नमो भगवते वासुदेवाय स्वाहा इदं बलभद्राय ओं नमो भगवते वासुदेवाय स्वाहा इदं बलभद्राय ओं ह्रीं स्वाहा इदं सुभद्रकाय ओं ह्रीं स्वाहा इदं सुभद्रकाय ओं ह्रीं स्वाहा इदं सुभद्रकाय ओं क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय स्वाहा इदं जगन्नाथाय ओं क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय स्वाहा इदं जगन्नाथाय ओं क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय स्वाहा इदं जगन्नाथाय ओं सहस्रारहुं फट् स्वाहा इदं सुदर्शनाय ओं सहस्रारहुं फट् स्वाहा इदं सुदर्शनाय ओं सहस्रारहुं फट् स्वाहा इदं सुदर्शनाय ओं श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमः। स्वाहा इदं महालक्ष्मी ओं श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमः। स्वाहा इदं महालक्ष्मी ओं श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमः। स्वाहा इदं महालक्ष्मी देव्यै ओं श्रीं ह्रीं श्रीं नमो भगवते माहेश्वरी अन्नपूर्णे स्वाहा इदं अन्नपूर्णाय ओं श्रीं ह्रीं श्रीं नमो भगवते माहेश्वरी अन्नपूर्णे स्वाहा इदं अन्नपूर्णाय ओं श्रीं ह्रीं श्रीं नमो भगवते माहेश्वरी अन्नपूर्णे स्वाहा इदं अन्नपूर्णाय ओं उग्रवीर महाविष्णु जलन्तं सर्वतोमुखं नृसिंहावेशन भद्रा मृत्योर्मृत्युं नमाम्यहम्। स्वाहा इदं लक्ष्मीनृसिंहाय ओं उग्रवीर महाविष्णु जलन्तं सर्वतोमुखं नृसिंहावेशन भद्रा मृत्योर्मृत्युं नमाम्यहम्। स्वाहा इदं लक्ष्मीनृसिंहाय ओं उग्रवीर महाविष्णु जलन्तं सर्वतोमुखं नृसिंहावेशन भद्रा मृत्योर्मृत्युं नमाम्यहम्। स्वाहा इदं लक्ष्मीनृसिंहाय ओं नमो भगवते रुद्राय स्वाहा इदं महारुद्रेश्वराय ओं नमो भगवते रुद्राय स्वाहा इदं महारुद्रेश्वराय ओं नमो भगवते रुद्राय स्वाहा इदं महारुद्रेश्वराय ओं पां पार्वती स्वाहा इदं पार्वती ओं पां पार्वत्यै नमः स्वाहा इदं पार्वती ओं पां पार्वत्यै नमः स्वाहा इदं पार्वती देव्यै ओं मुखं स्कन्धाय नमः स्वाहा इदं स्कन्धाय ओं गणपते नमः स्वाहा ओं स्कं भूर्भुवः स्वः ओं नन्दिन्ये नमः स्वाहा इदं नन्दिन्ये। ओं भृङ्गिन्यै नमः। ओं वृषभाय नमः। ओं नागराजाद्य अष्टनागकुलनागनागिनीभ्यो नमः। ओं कीर्तिमुखाय नमः। ओं शिवगणेभ्यो नमः। ओम आकृष्णेन रसा वर्तमानो निवेशन मृतवतं च हिरण्येन सवितारधनध्वजात् भुवनानि पश्यन। ओम आकृष्णेन रसा वर्तमानो निवेशन मृतवतं च हिरण्येन सवितारधनध्वजात् भुवनानि पश्यन। ओम पंचग्रहलोकपालेभ्यः। ओम पंचग्रहलोकपालेभ्यः। ओम पंचग्रहलोकपालेभ्यः। ओम ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ओम ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ओम ऐं ह्रीं क्लीं चामुण्डाय विच्चे।